अभिवादये अहमस्मि सुनील जोशी अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य किसान उन्नति मेला इति कार्यक्रमस्य उद्घाटनं करिष्यति। अस्मिन् मेलके कृषिक्षेत्रे पारंपरिक आधुनिक प्रविधीनां समावेशः कृषि पशुपालन नूतन प्रविधि आधुनिक कृषि संयंत्राणां च प्रदर्शनं भविष्यति। अस्मिन् लक्षशः कृषकाः भागं भजिष्यन्ति इति संभाव्यते। उत्तराखंड प्रशासनं संकट स्थितिं सम्मुखीकरोति। प्रशासनस्य नव विधायकानां भाजपानां दले सम्मतिरनन्तरं हरीश रावत प्रशासनं अल्पमते समायातम्। राज्यस्य प्रवर्तमान परिस्थिति विषये भाजपा नेतारः राज्यपालं मिलितवन्तः। अत्रांतरे उत्तराखंडस्य मुख्यमंत्रिणा हरीश रावतेन प्रोक्तं यत् असौ विधानसभायां प्रशासनस्य पक्षे बहुमतं प्रकटयिष्यति। साम्प्रतिके जीवने जनान् अध्यात्मक्षेत्रे प्रेरयितुं प्रसिद्ध युवा चित्रकारेण ध्यानपासिकेन ह्यः नवदिल्ल्यां एका चित्र प्रदर्शनी समायोजिता, यस्यां महात्मा बुद्धस्य विविध ध्यानावस्थाः प्रदर्शिताः। चित्रावलीयम् एकतो विश्वशान्तिम् उपदिशति, अपरतश्च चित्तम् आह्लादयति। संस्कृतं प्रति जनचेतना विषये व्याख्यान प्रस्तोता डॉक्टर प्रसाद प्रकाश जोशी गतवर्षाय महर्षि बादरायण व्यास सम्मानेन बहुमानितः। राष्ट्रपतिना प्रणव मुखर्जिना अस्मे एक लक्ष रूप्यकाणि स्मृति चिन्हं चोपायनी कृतम्। अद्य भारतस्य राष्ट्रपति महोदयैः महर्षि बादरायण व्यास सम्मान पुरस्कारेण सभाजनं मम कृतं यदस्ति, अहम् राष्ट्रपति महोदयान् प्रति आन्द्रोण्यं प्रकटयामि। प्रथमं तावत् विगत कतिपय वर्षेभ्यः अहं संस्कृतस्य अध्ययनं करोमि, अध्यापनम् अपि करोमि। पुण्यपत्तने डेक्कन् कालेज् विद्यापीठे संस्कृतकोशकार्यं प्रचलति। अस्मिन् कोशकार्ये अहं सम्पादकीय सहायकत्वेन कार्यं कुर्वन् अस्मि। संप्रति द्रुतवार्ताः। राजस्थानस्य पोखरणक्षेत्रे भारतीय वायुसैन्यबलेन निजमारक्षमताया प्रदर्शनं यदा कृतं तदा विश्वम् आश्चर्यचकितं जातम्। राष्ट्रपतेः प्रणव मुखर्जिनः प्रधानमन्त्रिणः नरेन्द्रमोदिनः उपस्थितौ आयरन् फिस्ट् इति सैन्यबलस्य अभ्यासे सेनायाः प्रबलं बलं दृष्टिपथम् आयातम्। हरियाणायां जाटारक्षणान्दोलनस्य सङ्कटं सम्प्रति मार्चमासस्य एकत्रिंशत् दिनाङ्कपर्यन्तं स्थगितम्। राज्यप्रशासनेन सह जाटनेतॄणां सञ्जातोपवेशने जाटनेतृभिः हरियाणाप्रशासनम् आरक्षणविधेयकं प्रस्तोतुं प्रोक्तम्। देशद्रोहस्य आरोपे निगटीकृतं जवाहरलालनेहरू विश्वविद्यालयस्य उमरखालिदः अनिर्वाणभट्टाचार्यश्चेति छात्रद्वयं दिल्ल्याः पटियाला हौस् न्यायालयेन षड्मासेभ्यः प्रतिभूत्यां विमुक्तम्। सर्वोच्च न्यायालयेन प्राशासनिक विज्ञापनेषु राज्यपालानां मुख्यमंत्रीणां संबंधित विभागीय मंत्रीणां च चित्राणि प्रकाशनार्थं अनुमतानि। निज प्राक्तन निर्णये सर्वोच्च न्यायालयेन केवलं राष्ट्रपतेः प्रधानमंत्रिणः भारतस्य प्रधान न्यायाधीशस्य च चित्राणि विज्ञापने प्रकाशनार्थं अनुमतानि आसन्। कारगिल युद्धस्य नायकः कर्नल दीप्तांशु चौधरी गतदिने भाजपादले सम्मिलितः। केन्द्रीयमन्त्रिणा जेपी नड्डा वर्येण तस्मै दलीय सदस्यता प्रदत्ता। अस्मिन् अवसरे केन्द्रीयमन्त्री राज्यवर्धन सिंह राठौरः अपि उपस्थितः आसीत्। केन्द्रीयमन्त्री वेंकैया नायडू एकस्मिन् कार्यक्रमे वित्तमन्त्रिणा अरुण जेटलिना लाइफ टाइम इति आजीवन पुरस्कारेण सम्मानितः। वित्तमन्त्रिणा अरुण जेटलिना ह्यः नवदिल्ल्यां षष्ठं राष्ट्रिय सामुदायिक रेडियो सम्मेलनं समुद्घाटितम्। सम्मेलनस्य विषयः भारते सामुदायिक रेडियो परिवर्तनं निरन्तरता च वर्तते। राष्ट्रिय सामुदायिक रेडियो सम्मेलनं सम्बोधयन् सूचना प्रसारण राज्यमन्त्री राज्यवर्धन सिंह राठौरः प्रावोचत् यत् प्रशासनस्य कतिपयनीतयः जनानां पार्श्वे नैव प्राप्नोति। एतदर्थम् अस्माभिः सामुदायिक रेडियो साधनस्य उपयोगः कर्तव्यः। द्विदिवसीय भाजपा कार्यकारिणी समित्याः उपवेशने प्रधानमन्त्रिणं नरेन्द्रमोदिनं दलाध्यक्षं अमितशाहं च समेत्य देशस्य कोणेभ्यः कार्यकारी सदस्याः भागं भजिष्यन्ति।
विंशति विश्व क्रिकेट स्पर्धायां गतदिने न्यूजीलैंड दलेन ऑस्ट्रेलिया दलं पराभूतम् अपरं च इंग्लैंड दलेन दक्षिण अफ्रीका दलं पराजितम्। डीडी न्यूज दर्शकाः सविनयं ज्ञाप्यन्ते यत् वार्तावली इति साप्ताहिक संस्कृत कार्यक्रमस्य प्रसारणम् अद्य सायं सार्धसप्तवादने भविष्यति। एतस्य च पुनः प्रसारणं रविवासरीय मध्याह्ने सार्धद्वादशवादने भविता। सरस्वत्याः उपासनमेव अस्माकं व्रतम्। फाल्गुन मासे पूर्णिमायां होलिकोत्सवः आमान्यते। यह पर्व होलिका दहन की पौराणिक कथा के साथ जुड़ा हुआ है। वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्।